आजुक विषय अछि वटसावित्री पूजन। वटसावित्री पूजा के मुख्य उद्देश्य दाम्पत्य जीवनक चिरायु कामनासँ कयल जाइत अछि, जाहिमे उल्लिखित अछि जे सावित्री सत्यवानक जान कोना कऽ यमराजसँ वरदान स्वरूप लेलथि और ओहि दिनसँ जेठ कृष्ण अमावस्या के वट सावित्री व्रतक विधान अछि। सौभाग्यक कामनासँ, दाम्पत्यक कामनासँ महिला लोकनि एहि व्रतके निर्वाह करै छथि। तऽ सुनल जाय जे वट सावित्री पूजाक केना हुए, कोना कयल जाय। एहिमे कहल गेल अछि जे वट वृक्षक नीचाँमे बैस कऽ या वट वृक्ष गमलामे लगा कऽ घर अपना आवास पर तखन ओकर पूजा करी। ओहिमे उल्लिखित अछि जे ई पूजा पूर्व मुँहे या उत्तर मुँहे कयल जाय। पहिले जल लऽ कऽ सिंचबाक अछि, ताहिमे कहल गेलै नमो वटमूले स्थितो ब्रह्मा वट मध्ये जनार्दन वटाग्रे तु शिवं विद्या सावित्री व्रत संयुता वट सिंचामि ते मूलं सलिलैर्मृतोपमैः। तकर बाद 5 बेर वा 7 बेर प्रदक्षिण युक्त प्रदक्षिण करैत लाल ताग वट वृक्षमे बान्हि ओहि कालमे पढ़ी नमो मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय वृक्षराज नमोस्तुते। तकर बाद पूजा स्थानमे बैस दीप प्रज्वलित कय गणेश गौरीक पूजा पंचोपचार करी। तदुपरि कुश तिल जल लय पढ़ी नमो अद्य ज्येष्ठ मासी कृष्ण पक्षे वट सावित्री अमावास्यायां शुभ पुण्यतिथौ अमुक गोत्राया अमुकी देव्या मम भर्तु आरोग्य अभिवृद्धये आत्मनश्च जन्म जन्मन्य वैधव्य सिद्धये पुत्र पौत्रादि अभिवृद्धये च वट सन्निहित ब्रह्मणा सह श्री सावित्री देव्या पूजन महं करिष्ये। ई संकल्प कयलाक बाद फूल और अक्षत ल कहिए नमो ब्रह्मणा सह श्री सावित्री इहागच्छ यह तिष्ठ इह सुप्रतिष्ठिता वरदा भव। तकर बाद फूल लय पढ़ी ब्रह्मपत्रासनस्थश्च ब्रह्माध्ययेश्चतुर्मुखः सावित्री तस्य ध्यातव्या वामोत्संगता सती आदित्यवर्णा धर्मज्ञा साक्ष्यमालाकरा तथा। तकर बाद फिर पुनः फूल लय आवाहन करी ब्रह्मणा सहितांग देवी सावित्री लोकमातरम सत्यवंतं धर्मराजं बटं चाव आवाहयाम। ओंकार पूर्विके देवी वीणा पुस्तक धारिणी वेद मातर नमस्तुभ्यं वैदभ्यं प्रियक्ष में। पुनः फूल लय आसन के लेल फूल लिअ, पढ़ी ब्रह्मणा सह सावित्री सत्य वत्स हिते अनधे गृहाणा शणकं हेमं धर्मं राज्य युतेन के ओंकार पूर्विके देवी वीणा पुस्तक धारिणी वेद मातर नमस्तुभ्यं वैदभ्यं प्रियक्ष में। इदं पुष्पासनं ब्रह्मणा सहितायै सावित्री दिव्यै नमः। तदुपरि जल लय गंगा जलं समानीतं पाद्यार्थं ब्रह्मणः प्रिये भक्त्या दत्तं धर्मराज सावित्री प्रतिगृह्यताम ओंकार पूर्विके देवी वीणा पुस्तक धारिणी वेद मातर नमस्तुभ्यं वैदभ्यं प्रियक्ष में। इदं पाद्यं ब्रह्मणा सहितायै सावित्री देव्यै नमः। तदुपरि पंचामृत ली, पढ़ी पयोदधि घृतं चैव शर्करा मधुसंयुतं पंचामृतेन स्नपनं क्रियतां परमेश्वरी ओंकार पूर्विके देवी वीणा पुस्तक धारिणी वेद मातर नमस्तुभ्यं वैदभ्यं प्रियक्ष में। इदं पंचामृत स्नानीयं ब्रह्मणा सह सावित्री देव ब्रह्मणा सहितायै सावित्री देव्यै नमः। तकर बाद फेर पुनः जल ली मंदाकिन्या समानीतं हेमाम्बुज सुवासितं परिवार जुते देवी नानार्थं प्रतिगृह्यताम ओंकार पूर्विके देवी वीणा पुस्तक धारिणी वेद मातर नमस्तुभ्यं वैदभ्यं प्रियक्ष में। इदं शुद्धोदक स्नानीयं ब्रह्मणा सहितायै सावित्री देव्यै नमः। तकर बाद लाल वस्त्र ली सूक्ष्म तंतुमयं वस्त्र युग्मं कापासि संभवं सावित्र्यै सत्यवक्त्रान्ते भक्त्या दत्तं प्रगृह्यताम्। इदं वस्त्रं ब्रह्मणा सहितायै सावित्री देव्यै नमः। तदुपरि जनौली सावित्री सत्यवत कान्ते धर्मराज सुरेश्वरी बटेन ब्रह्मणा सार्धं यज्ञोपवीतं प्रगृह्यताम्। इमे यज्ञोपवीते बृहस्पति देविते ब्रह्मणा सहितायै सावित्री देव्यै नमः। तकर बाद आभूषण के लेल द्रव्य ली भूषणानि च दिव्यानि मुक्ताहारयुतानि च त्वदर्थं पक्लितानि गृहान् शुभलोचने। इदं आभूषणानि ब्रह्मणा सहितानि सावित्री देव्यै नमः। तदुपरि चंदन ली कुंकुमा गुरु कर्पूर कस्तूरी रोचनायुतं चंदनं ते मया दत्तं सावित्री प्रतिगृह्यताम्। इदं चंदनं ब्रह्मणा सहितायै सावित्री देव्यै नमः। तब सिंदूर ली हरिद्रा कुंकुमं चैव सिंदूरं कजलान्वितं सौभाग्य द्रव्य संयुक्तं सावित्री प्रतिगृह्यताम्। इदं एतानि सौभाग्य द्रव्याणि ओहिमे काजर एना सिंदूर सब किछु लऽ कऽ एतानि सौभाग्य द्रव्याणि ब्रह्मणा सहितायै सावित्री देव्यै नमः। तदुपरि फूल ली माल्यादीनि सुगंधीनि मालत्यादि शुभानि च मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। एतानि पुष्पाणि ब्रह्मणा सहितानि सावित्री देव्यै नमः। तकर बाद अंग पूजा होइ छै बट वृक्ष में। अक्षत लय फूल लय नमो सावित्र्यै नमः पादौ पूजयामि। वटप्रियायै नमः जंघे पूजयामि। कमलपत्राक्ष्यै नमः कटिं पूजयामि। भूतवारिण्यै नमः उदरं पूजयामि। गायत्र्यै नमः कंठं पूजयामि। ब्रह्मणः प्रियायै नमः मुखं पूजयामि। सौभाग्यदात्र्यै नमः शिरं पूजयामि। अंग पूजा भेलाके बाद जल ली, धूप दीप जे ओतऽ जरैत अछि, प्रज्वलित अछि, ओकरा उत्सर्ग करी। ओकरा उत्सर्ग करि कऽ चढ़ाबी। तदुपरि कर्पूर जराबी, आरती करी। तकर बाद फूल लय नमस्कार करी। त्रिसंध्यं देवी भूतानां वंदनीया सुशोभने मया दत्ता च पूजेयं त्वां गृहान् नमोस्तुते। नमस्कार करी। तदुपरि फूल लय फेर पढ़ी। ओंकार पूर्विके देवी वीणा पुस्तक धारिणे वेदमातर नमस्तुभ्यं वैधव्यं प्रियक्षमे। एक पुष्पांजलि ब्रह्मणा सहिता सावित्री देव्यै नमः। तदुपरि शंखस्थ जल, फल, सुपारी या आम्र, लीची, ई सब ल पढ़ी। ओंकार पूर्विके देवी सर्वदुःख निवारणी वेतमातर नमस्तुभ्यं वैधव्यं प्रियक्षमे पतिव्रते महाभागे अग्नियाने शुचिस्मिते दृढ़वते दृढ़मते भर्तुश्च प्रियवादिनी अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च गृहानार्घं नमोस्तुते। इदं विशेषार्घं ब्रह्मणा सहिता सावित्री देव्यै नमः। तकर बाद पुनः जल ली पढ़ी, शंखस्थ जल पढ़ी। त्वया सृष्टं जगत्सर्वं सदैवासुरमानवं सत्यव्रतधरो देव ब्रह्मरूप नमोस्तुते। इदम् अर्घ्यं ब्रह्मणा सहित सावित्री देव्यै नमः। तकर बाद प्रार्थना करी। त्वं कर्म साक्षी लोकानां शुभाशुभ विवेचकः गृहानार्घं धर्मराज वैवस्वत नमोस्तुते। सावित्री ब्रह्म गायत्री सर्वदा प्रिय भाषिणी तेन सप्तीन मां पाहि दुःख संसार सागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभाचंद्रमंडले त्वमेव भूर्जगणमता त्वम् उद्धर वरानने। सौभाग्यं कुलवृद्धिं च देहि त्वं मम सुव्रते। जन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं वैधव्यं च देहि मे। सावित्री त्वं यथा देवी चक्षुर्वर्षशतायुतं पतिं प्राप्ता असि गुणिनं मम देवी तथा कुरु। अव्यगो यथा देवी सावित्र्या महितस्य ते अव्योगस्तथास्माकं भूयाज्जन्मनि जन्मनि। कर्म साक्षिं जगत्पूज्य सर्वबन्धप्रशान्ते संवत्सर व्रतं सर्वं परिपूर्णं तदस्तु ते। ई पढ़ि कऽ फूल दियनि और तकर तदुपरि कथा सुनैक विधान अछि, कथा सेहो सुनल जाय।